श्रीमद् वाल्मीकिरामायणं किष्किन्धाकाण्डं षट्त्रिंशः सर्गः। तारापरिसान्त्वनेन शान्तमनस्कं लक्ष्मणं सुग्रीवो राममहिमप्रशंसनपूर्वं समापराधं क्षमस्त्वेति प्रार्थयते। प्रकृतिं प्राप्तो लक्ष्मणः क्रोधोक्तं परुषं क्षमस्वेति सुग्रीवं प्रार्थ्य सम्प्राप्य रामं क्षमयेति तं नियुङ्क्ते। इत्युक्तस्तारया वाक्यं प्रश्रितं धर्मसंहितं मृदुस्वभावः सौमित्रिः प्रतिजग्राह तद्वचः। तस्मिन् प्रतिगृहीते तु वाक्ये हरिण हरिगणेश्वरः लक्ष्मणात् सुमहस्रासं वस्त्रं क्लिन्नमिवात्यजं ततः कण्टगतं माल्यं चित्रं बहुगुणं महत् चिच्छेदविमदश्चासीत्। सुग्रीवो वानरेश्वरः सलक्ष्मणं भीमबलं सर्ववानरसत्तमः अब्रवेत् प्रश्रितं वाक्यं सुग्रीवः सम्प्रहर्षयन् प्रणष्टा श्रीशकीर्तिश्च कपिराज्यं च शाश्वतं रामप्रसादात् सौमित्रे। पुनश्चाप्तमिदं मया कश्शक्तस्तस्य देवस्य कश्शक्तस्तस्य देवस्य ख्यातस्य स्वेन कर्मणा तादृशं प्रतिकुर्वीत अंशेनापि नृपात्मजम् सीतां प्राप्स्यति धर्मात्मा वदिष्यति च रावणं महायमात्रेण मया राघवस्वेन तेजसा। महाय कृत्यं किं तस्य येन सप्त महाद्गुरुमाः गिरिश्च वसुधा चैव बाणेनैकेन धारिताः। धनुर्विस्फारमानम्य यस्य शब्देन लक्ष्मण सशैला कम्पिता भूमिः महायैः किं नु तस्य वै। अनुयात्रां नरेन्द्रस्य करिष्येऽहं नरशभ गच्छतो रावणं हन्तुं वैरिणं स्फुरस्सरम्। यदि किञ्चित् अधिकाक्रान्तं विश्वासात् प्रणयेन वा प्रेष्यस्य क्षमितव्यं मे न कश्चित् नापराध्यति इति तस्य ब्रुवानस्य सुग्रीवस्य महात्मनः अभवन् लक्ष्मणः प्रीतः प्रेम्णा छेदमुवाचः। सर्वता हि मम भ्राता सनातो वानरेश्वरः त्वया नातेन सुग्रीव प्रश्रितेन विशेषतः यस्ते प्रभावः सुग्रीव यच्छते शोचमीदृशम् अर्हस्त्वं कपिराजस्य श्रियं भोक्तुम् अनुत्तमां। सहायेन तु सुग्रीव त्वया रामः प्रतापवान् वदिष्यति रणे शत्रून् अचिरान्नात्र संशयः। धर्मज्ञस्य कृतज्ञस्य सङ्ग्रामेष्व निवर्तिनः उपपन्नं च युक्तं च सुग्रीवै तव भाषितं दोषज्ञ प्रतिसामर्थ्ये कोऽन्यो भाषितुमर्हति। वर्जयित्वा मम ज्येष्ठं त्वां च वानरसत्तम सदृशश्चाश्रीरामेण विक्रमेण बलेन च सहायो दैवतै दत्ता चिराय हरिपुङ्गव। किं तु शीघ्रमितो वीर निष्क्रमत्वं मया सह सान्त्वयस्य वयस्यं च भार्याहरण दुःखितम्। यच्च शोकाभिभूतस्य दृष्ट्वा रामस्य भाषितं मया त्वं परुषान्युक्तं युक्तस्तत्क्षमस्व सखे मम। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे षट्त्रिंशः सर्गः।